तत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम्। वीरेशं तं नमाम्यहम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत् तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। आबाहुपुरुषाकारं शङ्खचक्रगदाधरं सहस्रशिरसं श्वेतं पतञ्जलिमुपास्महे। सम्प्रति उद्योतनं पठनीयम्। किं पुनः इति। कानि पुनरस्य इति येन पृष्टं स एव कथं पृच्छति किं पुनरिति इति। यतः कानि पुनः व्याकरणाध्ययनस्य प्रयोजनानि इति सः व्याकरणविषयकतया प्रयोजनानि पृष्टानि। इत्युक्ते व्याकरणं ये अधिजिगांसमानाः वर्तन्ते तेषां कृते एव इदं प्रयोजनम् इति निश्चितत्वम् अस्ति इति कृत्वा पुनः सः अत्र प्रष्टुं नार्हति इत्याशयः। अतः वैदिकाः ये वर्तन्ते वेदाध्ययनं कुर्वाणाः तेषां कृतेपि इदं प्रयोजनम् उच्यते वा इति पूर्वमुक्तं। तदेव किं पुनः इति भाष्यमाक्षिप्य नन्विति। व्याकरणाध्ययनस्य प्रयोजनप्रश्ने फलोक्तेः तस्यैव निश्चितत्वात् अन्यविषयपरतया तस्य अनुपपन्ना इत्यर्थः। व्याकरणाध्ययनमेव प्रयोजनम् इति पूर्वं पृष्टं। तत्र च व्याकरणाध्ययनस्य फलानि उक्तानि वर्तन्ते। प्रधानानि उक्तानि रक्षोहागमलघ्वसन्देहाः इति। एवं दुष्टशब्दः यदधीतं यस्तु प्रयुङ्क्ते इति आनुषङ्गिकप्रयोजनान्युक्तानि। अतः पुनः सः प्रश्नं न करोति। फलोक्तेः तस्यैव निश्चितत्वात् तत्प्रयोजनस्य निश्चितत्वात् अन्यविषयपरतया तस्य अनुपपन्ना। अतः अन्यविषयतया प्रश्नः न उपपद्यते। इत्युक्ते वेदं ये अधिजिगांसमानाः वर्तन्ते तेषां कृतेपि इदं प्रयोजनम् उच्यते वा। यानि प्रयोजनानि उक्तानि तानि प्रयोजनानि वेदाध्येतॄणामपि वा वेदम् अधिजिगांसमानानामपि वा। अतः तत्र उपपत्तिर्न भवति इति। एवं तर्हि भाष्यकारः प्रयोजनान्वाख्यानस्य विषयविभागं दर्शयति। विषयविभागः इत्यस्यापि तात्पर्यं नागेशेन उक्तं। किमिति वेदाध्ययनविषये प्रयोजनं न पृच्छ्यते चेत् किमिति व्याकरणाध्ययनविषये प्रयोजनं पृच्छ्यते। व्याकरणाध्येतुः प्रयोजनजिज्ञासायां प्रयोजनं वाच्यं। तज्जिज्ञासायाः बालकानाम् अभावात् तन्न वाच्यम् इति मध्यस्थशङ्काम् इदानीन्तनानां तत्सम्भव उपपादने निरस्यति इति भावः।
व्याकरणाध्येतुः प्रयोजनजिज्ञासायां व्याकरणं यः अध्येतुम् इच्छति, व्याकरणाध्येतुः इति उक्तम्, इतोपि न लब्धवान्, व्याकरणम् अध्येतुम् इच्छति, अतः तदानीं प्रयोजनजिज्ञासायां तस्य प्रयोजनजिज्ञासा अस्ति चेत् एतस्य व्याकरणस्य अध्ययने किं प्रयोजनम् इति तदानीं प्रयोजनं वाच्यम्। तज्जिज्ञासायाः बालकानाम् अभावात् तन्न वाच्यम्। बालकाः ये भवन्ति अत्यन्तं कुमाराः, तेषां तु सा जिज्ञासा न भवति। प्रयोजनमन्तरेव गुरुवादीनां प्रवर्तनाय एव ते प्रवर्तन्ते इति। अतः मध्यस्थशङ्काम् इदानीन्तनानां तत्सम्भवोपादाने उपादानेन निरस्यते इति। अतः इदानीं मध्यस्थाः वयम् इत्युक्ते कः आशयः इत्युक्ते तथा पूर्वस्मिन् काले यथा आदौ व्याकरणम् अधीत्य अनन्तरं वेदम् अधीयते स्म तथा इदानीं नास्ति। वयं मध्यस्थाः, वी आर् इन् मिडिल् एज् इति। नाम मिडिल् एज् इत्युक्ते युगः इति उच्यते खलु। अतः सम्प्रदायः परिवर्तितः। इदानीं तु आदौ वेदम् अधीयते, अनन्तरं व्याकरणं पठन्ति, तथा विधे काले वयं स्मः इति। अतः तत्सम्भवोपपादनेन निरस्यति। एवञ्च एते इदानीन्तनाः प्रयोजनं पृच्छन्ति इति चेत् तर्हि तत्र यथा न पृच्छ्यते तर्हि अत्रापि न प्रष्टव्यम् इति विषयविभागः। वर्तमानकालविषयत्वमिति यावत् विषयविभागः इत्युक्ते वर्तमानकालत्वम्। इदानीन्तनानाम् एतादृशी शङ्का नोपपद्यते। वेदः निष्कारणतया पठ्यते चेत् तदङ्गभूतस्य व्याकरणस्यापि पठनं निष्कारणतया एव कर्तव्यम् इति आशयः। तमेव विशदयति पुरा इति। तद्भाष्ये नाम पुरा वेदाध्ययनात् पूर्वम् इति तद्वर्तते। तस्य नाम कयटस्य व्याख्यानं प्राचीनकाले एवं पठन्ति इति तद् अग्रे भाष्येपि अस्ति। ननु उपाकर्मानन्तरं स्वाध्यायेषु वेदाध्ययनम् अनध्यायेषु अङ्गाध्ययनम् इति क्रमम् अतिक्रम्य कथं पूर्वम् अङ्गाध्ययनम् इति चेत् इदानीम् एवं दृश्यते। उपाकर्म अनन्तरम् उपाकर्म क्रियते, उपाकर्म अनुष्ठीयते, उपनयन अनन्तरम् उपाकर्म समाप्य ततः परं वेदाध्ययनम् आरभ्यते इदानीन्तनैः। तत्रापि कश्चित् सम्प्रदायः एवं वर्तते यत् उपाकर्मणः अनन्तरं वेदाध्ययनं स्वाध्यायकालेषु क्रियते। इत्युक्ते प्रतिपत्, चतुर्दशी, पूर्णिमा, अमावास्या, अष्टमी एताः तिथयः अनध्ययनतिथयः। एतासु तिथिषु अध्ययनं न कर्तव्यम् इति धर्मशास्त्रं वदति। प्रतिपत् पाठनाशिनी इति उच्यते। रामायणेऽपि प्रतिपत् पाठशीलस्य विद्येव तनुताङ्गता इति हनुमान् चिन्तयति। यदा सीतायाः दर्शनं करोति लङ्कायां तदानीम् इयम् एवं कथमेवमस्ति, अत्यन्तं कृशा शुष्का। प्रतिपत्पाठं यः करोति, प्रतिपदि यः अध्ययनं करोति तस्य यथा विद्या न भवति, सा विद्या फलभूता न भवति, नाम तां विद्यां न धर्तुं शक्नोति, तथा प्रतिपत्पाठशीलस्य विद्या इव तनुताङ्गता अत्यन्तं कृशा वर्तते इति। अतः एवं स्वाध्यायकालः इति प्रतिपद, अष्टमी, चतुर्दशी, पूर्णिमा अथवा अमावास्या इति तत्र अनध्ययनदिवसाः उक्ताः।
कदाचित् त्रयोदशी अपि व्याकरणस्य अनध्ययनम् इत्यपि वदन्ति। व्याकरणाध्ययनस्य अनध्ययनदिवसः इत्युक्ते त्रयोदश्यां पाणिनिः एवं दिवं जगाम इति वदन्ति। अतः त्रयोदश्यामपि व्याकरणाध्ययनं न क्रियते स्म इत्यपि अहं पाठितः। इदानीं किमुच्यते इत्युक्ते एतत् तिथि भिन्नदिवसाः स्वाध्यायकालः। कदाचित् सम्प्रदायः एवमपि वर्तते, एतद् भिन्नतिथिषु वेदाध्ययनम्, एतासु तिथिषु नाम अनध्ययनकाले शास्त्राध्ययनम् इति कुर्वन्ति स्म इति। इदानीं तं क्रमम् उल्लङ्घ्य आदौ अङ्गाध्ययनम् इति एवं कथं सम्भवति इति पृच्छन्नस्ति अन्नंभट्टः। ननु उपाकर्मानन्तरं स्वाध्यायेषु वेदाध्ययनं, स्वाध्यायेषु इत्युक्ते प्रतिपदष्टमी, चतुर्दशी, पूर्णिमा, अमावास्या, एतद् भिन्न दिवसाः स्वाध्यायदिवसाः। अतः तदानीं वेदाध्ययनम्। अनध्यायेषु इत्युक्ते पूर्वोक्तासु तिथिषु अङ्गाध्ययनम् इति क्रमः वर्तते। नाम तस्य काले तथा क्रमः आसीदिति अनुमातव्यम्। तं क्रमम् अतिक्रम्य कथं पूर्वम् अङ्गाध्ययनं, तं क्रमम् उल्लङ्घ्य कथं प्रथमतः वेदाङ्गानाम् अध्ययनम् इति चेत् अत्र आहुः। व्याकरणस्य अर्थज्ञाने स्वरूपे च उपयोगः वेदस्य अस्ति। व्याकरणाध्ययनम् आदौ क्रियते चेत् तदानीं वेदस्य स्वरूपज्ञानमपि भवति, यतः उच्चारणादिस्थानान्यपि व्याकरणे अपि आश्रितानि। एवमेव अर्थज्ञानमपि भवति इति कृत्वा व्याकरणस्य अर्थज्ञाने स्वरूपे, स्वरूपे इत्युक्ते वेदस्वरूपे तत्तद् वर्णानां स्वरूपज्ञानमपि लभ्यते। एवञ्च उपयोगः अस्ति, वेदस्य अस्ति। अतः एतत् इतराङ्गसाधारणं न, शिक्षादिसाधारणतया नास्ति इति तदुक्तं भाष्ये स्थानकरणे इति। अत्र इदानीं भाष्यस्य मूलं पठामः। पुराकल्पे एतदासीत्, इदमेव कैयटः प्रथममेव उक्तवान्। पुराकल्पे एतदासीत्, संस्कारोत्तरं ब्राह्मणाः व्याकरणं स्म अधीयते। संस्कारः इत्युक्ते उपनयनम् अनन्तरं ततः परं श्रावणपूर्णिमायां यद् उपाकर्म इति उच्यते तच्च समाप्य संस्कारोत्तरकालम् इत्युक्ते व्याकरणं स्म अधीयते। तेभ्यः तत्तत् स्थानकरण अनुप्रदान करणनादानुदानप्रदानज्ञेभ्यः वैदिकाः शब्दाः उपदिश्यन्ते। अधीतव्याकरणेभ्यः तेभ्यः छात्रेभ्यः स्थानकरणनाद अनुप्रदानज्ञेभ्यः तेभ्यः छात्रेभ्यः इदानीं स्थानं करणं, करणम् इत्युक्ते नासिका करणम् इति पक्षः वर्तते। नासिका स्थानमुच्यते इत्युक्तम्, अनुस्वारयमानाञ्च नासिका स्थानमुच्यते इति। एवं नादाः, हषःसंवाराः नादाः घोषाः इति। एवम् एतत् स्थानकरणादिकं ये जानन्ति छात्राः, तेभ्यः शब्दाः उपदिश्यन्ते, वैदिकाः शब्दाः उपदिश्यन्ते, इषेत्वोर्जेत्वा इत्यादयः। अद्यत्वे न तथा, अद्यत्वे तथा न उपदिश्यन्ते। वेदमधीत्य त्वरिताः वक्तारो भवन्ति। वेदमधीत्य ते वक्तारः जायमानाः वर्तन्ते। किं वक्तारः?
कस्य वक्तारः इति वा वेदान्नो वैदिकाः शब्दाः सिद्धाः लौकाच्च लौकिकाः अनर्थकं व्याकरणम् इति। एवं वेदम् अधीत्य ततः परं ते एवं वदन्तः सन्ति वेदात् अस्माभिः वैदिकाः शब्दाः ज्ञाताः लोकात् लौकिकाः शब्दाः ज्ञाताः अतः एतद् व्याकरणम् अनर्थकम् इत्युक्ते निष्प्रयोजनकम्। तेभ्यः एवं विप्रतिपन्नबुद्धिभ्यः अध्येतृभ्यः आचार्यः इदं शास्त्रम् अन्वाचष्टे इमानि प्रयोजनानि अध्येयं व्याकरणम् इति। तेभ्यः विप्रतिपन्नबुद्धिभ्यः इत्युक्ते व्याकरणं पठ्यते चेत् किं प्रयोजनम् इति विप्रतिपन्ना बुद्धिः येषां वर्तते तादृशेभ्यः अध्येतृभ्यः आचार्यः सुहृद्भूत्वा एवं वदन्नस्ति अध्येयं व्याकरणम्। अद्यत्वे शब्दः निपातः अस्मिन् काले इत्यत्र अर्थे वर्तते। अद्यत्वे इति शब्दः निपातः वर्तते इति। अद्य भावः अद्यत्वं तस्य भावस्ततलौ इति तन्न सम्भवते। किमर्थम् अद्य इत्यपि निपातितं तत्र निपातः न निपातितं तस्य इदानीम् इति एवं अस्मिन् दिवसे इति अर्थद्वयम् उच्यते। मनोरमायां ग्रहणशास्त्रस्य अद्याप्यनिष्पत्तेः इति अद्यापि इत्युक्ते अणुदित्सूत्रम् एतावतापि नोत्पन्नम् इति। अतः अद्य इति इदानीम् इत्यर्थे तत्र प्रयोगः। ग्रहणशास्त्रस्य अद्याप्यनिष्पत्तेः इति। अतः अत्र एवं अस्मिन् काले इत्यर्थः नोपलभ्यते यतः तं प्रत्ययं विनापि सः अर्थः उपलभ्यमानः वर्तते। स्वार्थे अयं त्वप्रत्ययः इति यद्यपि चतुर्वर्णादीनां स्वार्थोपसंख्यानम् इति उच्यते चत्वारो वर्णाः एव चातुर्वर्ण्यम् इति तदनाश्रित्य अत्र एवम् उच्यते। एवञ्च अस्मिन् काले इत्यत्रार्थे वर्तते। त्वरिताः कस्मिन् विषये त्वरिताः इत्युक्ते विवाहादौ त्वरिताः ते एवं वदन्तः सन्ति अध्येतारः व्याकरणम् अनर्थकम् इति। अतः तेषां कृते प्रयोजनं वक्तव्यम् इति। भाष्ये उत्तरमाह पुराकल्पे युगान्तरे इत्यर्थः। संस्कारः उपनयनम् अनन्तरं तदङ्गभूत उपाकर्मापि करणम् आभ्यन्तरप्रयत्नः अनुप्रदानं नादादिबाह्यप्रयत्नः तथा च आभ्यन्तरप्रयत्नान् एवं बाह्यप्रयत्नान् स्थानादिकं ये जानन्ति तेषां कृते वैदिकाः शब्दाः उपदिश्यन्ते। तदानीम् उच्चारणेऽपि किञ्चित् सौकर्यं भविष्यति। इदानीमपि यथा 10 दिनादिक सम्भाषणशिबिरादिकं सञ्चाल्य यथा पाठाः आरभ्यन्ते तथा तेन अधीतव्याकरणशिक्षेभ्यः इत्यर्थः इति। अधीतव्याकरणशिक्षेभ्यः अधीतं व्याकरणं शिक्षा च इति। यथा स्थानादीनां साक्षात् कथनम् अत्र नास्ति। वर्णानां स्थानानि शिक्षायाम् उक्तानि अकुह विसर्जनीयानां कण्ठः इचुवेशानां तालु इति शिक्षावाक्यानां संग्रहरूपतया भट्टोजिदीक्षितैः तथा उक्तम्। अतः शिक्षा अपि अत्र व्याकरणस्य अङ्गभूता एव भवति इत्याशयः। अथ शिक्षां प्रवक्ष्यामि पाणिनीयं मतं यथा इति आदिना पाणिनीयशिक्षा उपक्रान्ता वर्तते। तत्र स्युर्मूर्धन्या रुटुरषा तालौ या ओष्ठजा उकु इत्यादिना तत्र स्थानान्युक्तानि।
एवञ्च अधीतव्याकरणशिक्षेभ्यः, अधीतं व्याकरणं शिक्षा येन यैः अधीतव्याकरणशिक्षाः तेभ्यः तेभ्यः वैदिकशब्दाः उपदिश्यन्ते अस्माभिः। ते तदानीमपि कर्मानुष्ठानफलकत्वं वेदस्य जानन्तः नित्यत्वं वा तदध्ययनस्य जानन्तः न तदध्ययनप्रयोजनं पृच्छन्ति इति न कदाचिदपि वेदाध्ययनप्रयोजनोपदेशः इति तात्पर्यम्। ते तदानीमपि कर्मानुष्ठानफलकत्वं वेदस्य जानन्तः नित्यत्वं कर्माध्ययनफलकत्वं कर्मानुष्ठानफलकत्वं कर्मणाम् अनुष्ठाने सति फलं भवति इति तत् उक्तफलं वा अथवा चित्तशुद्धिर्वा फलम् अनन्तरं नित्यत्वं च वेदस्य ज्ञात्वा तदध्ययनस्य जानन्तः न तदध्ययनप्रयोजनं पृच्छन्ति, वेदाध्ययनप्रयोजनं किम् इति न पृच्छन्ति इति। अतः न कदाचिदपि वेदाध्ययनप्रयोजन उपदेशः इति तात्पर्यम्। अतः यथा व्याकरणप्रयोजनोपदेशः उक्तः तद्वत् वेदाध्ययनप्रयोजनोपदेशः न क्रियते। तर्हि अत्र किमर्थं क्रियते इदानीं? तदा न कृतं चेत् अधीतव्याकरणेरपि पूर्वं। किन्तु विपरीतमिति, अद्यत्वे तु विपरीतमस्ति, पूर्वं तथा न पृच्छन्ति स्म इति। किन्तु इदानीं तु पृच्छन्ति। अत एव इदानीमपि संस्थाभिः एवं किमपि पाठ्यक्रमः कोऽपि पाठ्यक्रमः उच्यते चेत् तदानीं एम्प्लायबिलिटी किं, प्रयोजनं किम्, एवं कति उद्योगं प्राप्तवन्तः, कति अन्यत्र क्षेत्रेषु कार्यं कुर्वाणाः वर्तन्ते, एतादृशाः प्रश्नाः अपि इदानीं संस्थासु दृश्यन्ते। तदेव उच्यते इदानीं विपरीतमस्ति इति। अतः पृच्छन्तः सन्ति। भाष्ये आचार्यपदेन शास्त्राध्यापकः भाष्यकृदेव विवक्षितः। आचार्यः अत्र आचार्यः इदं शास्त्रम् अन्वाचष्टे इमानि प्रयोजनानि अध्येयं व्याकरणम्। आचार्यः अन्वाचष्टे इति उच्यते। नाम आचार्यः अहमेव वदन्नस्मि इति वक्तव्यम्, किन्तु प्रथमपुरुषः उच्यते। एवं व्यवहारेऽपि दृश्यते सभादिषु अन्ते इत्येवम् उक्त्वा विरमत्ययं जनः इति वदन्ति। कः जनः विरमति? अयमेव यः वदन्नस्ति स एव विरमति। किन्तु तेन यदा उच्यते तदानीम् इत्येवम् उक्त्वा अहं विरमामि इति वक्तव्यम्। किन्तु विरमत्ययं जनः इति नाम प्रत्यक्त्वरूपधर्मो वा पराक्त्वरूपधर्मो वा तत्र न विवक्षितः। अतः मध्यमोत्तमयोः प्रयोगः नास्ति। एवञ्च शेषे प्रथमः इति प्रथमपुरुषः। एवञ्च आचार्यपदेन शास्त्राध्यापकः भाष्यकृदेव अत्र विवक्षितः इति। इदं शास्त्रम् इति प्रयोजनान्वाख्यानम् इत्यर्थः। इदं शास्त्रम् एतादृशं वर्तते, तत्र प्रयोजनानि इमानि वर्तन्ते इति अन्वाख्यानं तथा कर्तव्यम् आपतितम् इति। नाम एड्वर्टैस्मेण्ट् अपि अपेक्ष्यते इति भाष्यकाराः गृहीतवन्तः। यतः शास्त्राध्ययनं लुप्तं, लुप्ते काले किञ्चित् एवं प्रचारः अपि कर्तव्यः भविष्यति। अत एव तैः किमुच्यते? सूत्राणि चाप्यधीयानः इष्यते वैयाकरणः इति। सूत्राणि अधीयानः, सूत्राणि चाप्यधीयानः इत्युक्ते वृद्धिरादेशदेङ्गुणः इको गुणवृद्धिः इति सूत्रं पठन् अस्ति, इतोपि तस्य अर्थं न ज्ञातवान्। इदानीम् अयं वैयाकरणो वा न वा इत्युक्ते अयमपि वैयाकरणः एव इति उक्तं तैः। किमर्थं? तथा अनुक्त्वा अयं केवलं सूत्रमेव पठन् अस्ति, तस्य अर्थं न जानाति, अतः अस्मिन् वैयाकरणत्वं कथम् इति उच्यते चेत् तस्य दुःखं भवति। तत्र यदि अयमपि वैयाकरणः इति उच्यते चेत् अहमपि व्याकरणं पठेयम्।
अतः सर्वान् सङ्गृह्णन्ति भाष्यकाराः। तदुक्तं भाष्ये स्थानकरणेति। तथा च पूर्वमपि व्याकरणाध्ययनं युक्तमेवेति आशयः। पूर्वमपि इत्युक्ते कस्मात् पूर्वं, वेदाध्ययनात् पूर्वं व्याकरणाध्ययनं युक्तमेव। ननु अन्यदपि इत्येतत् ओम् इत्यादिना एकवाक्यं भिन्नवाक्यं वा? अन्यदपि इति न पुनरन्यदपि किञ्चित् ओम् इत्युक्त्वा वृत्तान्तशः शम् इत्येवमादीन् पठन्ति इति तत्र उच्यते अन्यदपि इत्येतत् ओम् इत्यादिना एकवाक्यं वा भिन्नवाक्यं वा? आद्ये नपुंसकैकवचनान्तस्य पुल्लिङ्गबहुवचनान्तेन समानाधिकरण्य आयोगः। यथा पठन्ति इति तत्र इत्येवमादीन् शम् इत्येवमादीन् शब्दान् पठन्ति इति वर्तते, अतः बहुवचनं वर्तते। एवञ्च अन्यदपि इत्येतत् ओम् इत्यनेन एकवाक्यतां प्राप्नोति वा न वा इत्युक्ते यदि एकवाक्यता इति उच्यते चेत् तदानीं तत्र एकवचनं वर्तते, अन्यत् इत्यपि नपुंसकलिङ्गे वर्तते, पठन्ति इति बहुवचनं वर्तते। एवं यद् वचनव्यत्यासः अस्ति इति कृत्वा अत्र समानाधिकरण्यं न भवति। अनन्तरं द्वितीये प्रथमान्तं द्वितीयान्तं वा? द्वितीये इत्युक्ते एकवाक्यं न भिन्नं वाक्यम् इति चेत् तर्हि अन्यत् इति प्रथमान्तं वा द्वितीयं वा? अन्यदपि प्रयोजनम् इति वा, अथवा अन्यदपि पठन्ति इति वा? एवञ्च द्वितीये प्रथमान्तं द्वितीयान्तं वा? आद्ये विषयप्रयोजनव्यतिरिक्तसम्बन्धाधिकारपरो वाच्यं परं वाच्यं। विषयप्रयोजनव्यतिरिक्तसम्बन्धाधिकारी परं तत् आद्ये इत्युक्ते प्रथमान्तम् इति। तदानीं विषयप्रयोजनव्यतिरिक्तसम्बन्धाधिकारी विषयप्रयोजनव्यतिरिक्तसम्बन्धः इति उच्यते। यतः इतोपि नारब्धवान् सः, अतः सम्बन्धः अधिकारी परं तद्वक्तव्यम्। तत्र व्याकरणमेव इत्येवकारानुपपत्तिः, प्रश्न अननुगुणं च उत्तरं स्यात्। तदानीं व्याकरणमेव इति एवकार अनुपपत्तिः इति न पुनरन्यदपि किञ्चित् इत्युक्त्वा वृत्तान्तशः इत्येवमादीन् इत्यस्ति। अनन्तरं ततः पूर्वं किं पुनर्दं व्याकरणमेव अधिजिगांसमानेभ्यः इत्यस्ति। तर्हि व्याकरणमेव अधिजिगांसमानाः सन्ति चेत् तेषां कृते अन्यत् किमर्थं वक्तव्यम्? अतः तन्न सङ्गच्छते। द्वितीये क्रियापदाभावात् अनन्वयः, अतः वेदमिति। नाम द्वितीयान्तम् इति वदामश्चेत् तर्हि कस्मिन् कर्मणि इदं कर्म, कस्यां क्रियायाम् इदं कर्म, नाम एतत् कर्मतानिरूपकक्रिया का वर्तते? अत्र कापि क्रिया नास्ति, अतः वेदमिति इति। वेदमिति इत्युक्ते पुरा वेदाध्ययनात् पूर्वं व्याकरणम् अधीयते इति तेषां कृते एतत् प्रयोजनं न वक्तव्यम् इति तत्। भाष्ये किञ्चित् इत्यनन्तरम् अधिजिगांसमानेभ्यः इत्यनुशङ्का। अन्यदपि किञ्चित् इत्युक्ते अन्यदपि किञ्चित् अधिजिगांसमानेभ्यः, तत् किञ्चित् इत्युक्ते तदेव वेदम् अधिजिगांसमानेभ्यः। किं तदित्याकाङ्क्षायाम् ओम् इत्यादि भाष्ये। अतः किं तत् इत्युक्ते ओम् इति। ओम् इति अङ्गीकृत्य इति उच्यते। यतैः अङ्गीकृत्य इति उच्यते चेत् सम्यक् अस्ति, किन्तु वेदाध्ययनस्य आरम्भः श्रीगुरुभ्यो नमः हरिः ओम् इति उच्यते। तत्र ओङ्कारः विवक्षितः इत्यपि वक्तुं शक्यते, अथवा उक्तया रीत्या
ओम इति वेदाध्ययनं त्वया कर्तव्यम् इत्युक्ते ओम इत्युक्त्वा एवं श्रीगुरुभ्यो नमः हरिः ओम इत्यारभ्य इषेत्वोर्जयत्वा इत्यादि पठन्ति। पठन्ति इत्यनन्तरं ये तेभ्योऽपि इत्यध्याहारः। अग्रे इत्येवमादीन् शब्दान् पठन्ति तेभ्यः अपि इदं प्रयोजनम् अन्वाख्यायते वा इति। पुरा इत्यादि परिहारभाष्यमपि परिहारभाष्यम् इति ज्ञेयम्। तस्य समाधानम् उच्यते एतत् परिहारभाष्यम्। पूर्वम् एवमासीत् इदानीं तु विपरीतमस्ति। अतः पूर्वं यद् भाष्यं वर्तते किं पुनरिदम् इत्यारभ्य शम् इत्येवमादीन् शब्दान् पठन्ति इति तत् प्रश्नपरतया उच्यते। तदानीमेव पुरा कल्पे इति उत्तरम् इत्यपि सङ्केत्स्यते। ननु ओम् इत्युक्त्वा इत्यस्य प्रकृतो उपयोग अभावः अतः अभीति इति। तत्र ओम इत्यस्य ओम इत्युक्त्वेति इति अभ्युपगम्य अंगीकृत्य त्वया वेदाध्ययनं कर्तव्यम् इत्युक्ते अंगीकृत्य इत्याशयः। यतः वेदे तु तथा ओंकारः कर्तव्यः इति विधिरस्ति, व्याकरणे तथा ओंकारः कर्तव्यः इति सम्प्रदायः अपि नास्ति। यथा वेदे प्रयोजनाभावम् अभ्युपेत्य प्रयोजनज्ञानम् अनपेक्ष्य प्रवृत्तिः, तथा व्याकरणाध्ययनेऽपि शंका तात्पर्यम्। वेदे प्रयोजन अभावम् अभ्युपेत्य अभ्युपेत्य इत्युक्ते प्रयोजनं नास्ति इति अंगीकृत्य इत्युक्ते प्रयोजनं नास्ति इति न, प्रयोजनज्ञानम् अन्तरैव इति। एतावता प्रयोजनं नास्ति इति तु न तात्पर्यम्। वेदाध्ययनस्य प्रयोजनं नास्ति इति उच्यते चेत् कथम्? किन्तु तद्दृष्ट्या अध्ययनं न कर्तव्यम्, केवलम् अध्ययनं कर्तव्यम् इति दृष्ट्या कर्तव्यम् इति। तत्पूर्वमपि उक्तं निष्कारणं दृष्टं कारणम् अनपेक्ष्य। अतः प्रयोजनाभावम् अभ्युपेत्य इति उक्तवान्। नाम वस्तुतः यथाश्रुतार्थः कथं प्रतीयते? वेदाध्ययनं क्रियते चेत् किमपि प्रयोजनं न भवति इति उक्तं चेत् अस्तु प्रयोजनं न भवतु इति अंगीकृत्य सः अध्ययनं करोति इति वद् भाति। वस्तुतः तत् प्रयोजनं नोक्तं, प्रयोजनाभावोऽपि नोक्तः। अतः अस्याः पङ्क्तेः आशयः कः भवति? प्रयोजनज्ञानम् अन्तरैव इति तात्पर्यम्, प्रयोजनाभावम् अङ्गीकृत्य इति न। एवं व्याकरणाध्ययनेऽपि प्रवृत्तिः भवितुमर्हति इति शङ्का तात्पर्यम्। वृत्तान्तशब्दार्थमाह इति प्रपाठः, प्रकर्षेण पाठः। वृत्तान्तशः इति वृत्तान्तः प्रपाठकः उच्यते इति। वृत्तान्तं वृत्तान्तम् इति वृत्तान्तशः इति शस्प्रत्ययः इति व्याख्या। वृत्तान्तशब्दार्थमाह प्रपाठ इति। प्रपाठः इत्युक्ते प्रकर्षेण पाठः प्रपाठः इति। पाठस्य प्रकर्षः नाम स्वाधीनोच्चारण संपादकत्वम्। स्वाधीनोच्चारण संपादकत्वम् इत्युक्ते इदानीं वयं स्वाधीनोच्चारण संपादकत्वं कर्तुं न शक्नुमः। पुस्तकम् एवं दृष्ट्वा एव अत्र उच्चारणं क्रियते। वेदस्य तु तथा न, पुस्तकादि अन्य निरपेक्षया एव उच्चारणं कर्तुं यथा शक्तिर्लभ्यते तथा इति। अतः प्रपाठकः इत्युक्ते प्रकर्षेण सह पाठः, नाम स्वयं यथा वक्तुं शक्नोति तथा पठनं कर्तव्यं कृतं च। वृत्तान्तमिति क्रियाविशेषणं वृत्तान्तशः इति। अतः सर्वोऽपि वृत्तान्तः यथा प्रपठितः भवेत् तथा वृत्तान्तः यथा भवति तथा।
वृत्तस्य इत्युक्ते अध्ययनं वृत्तं प्रवृत्तं तस्य अन्तः इत्युक्ते निश्चये सति भवति। अर्थात् इदं सम्यक् अहं वक्तुं शक्नोमि इति निश्चयः यदा भवति तदानीमेव तस्य समाप्तिः। अतः पठनकर्मणि तत् वृत्तस्य अन्तत्वम्। स्वाधीनोच्चारणक्षमं यथा भवति तथा पठति इत्यर्थः। स्वाधीनोच्चारणम् अत्र अधीनः केवल अधीन इति न भवति, स्वाधीन पराधीन अन्याधीन अनधीन इति, यतः अध्युत्तरपदादेव ख प्रत्ययः भवति। केवलम् अधीन इति तस्मात् न भवति। किन्तु कर्तरि अधीने इति भाष्यप्रयोगः अस्ति, कर्तरि अधीने इति। तत्र कैयकः वदति ईनः इति ऐश्वर्यार्थकः इति शब्दः इति, एवञ्च हरौ इति अधिहरि इतिवत् ईने इति अधीनं तस्मिन् अधीने इति भवति इति। यः ऐश्वर्यवान् तस्मिन् इत्युक्ते ऐश्वर्यवती तद्भिन्नः कथं भवति, तस्य स्वत्वेन भवति। अतः तदधीनम् इत्यनेन यथा अन्याधीनता भवति तद्वत् ऐश्वर्यवान् यः वर्तते तदधीनतया एव भवति। यतः ईने इत्यधीनम् इति तस्मिन् तद्भिन्नाः तदधीनतया एव भवन्ति इति कृत्वा अयम् आर्थिकः अर्थः कथञ्चित् उपलब्धं शक्यः इति कैयकः उक्तवान्। अतः केवल अधीने इति उच्यते चेत् असाधुत्वम् इति नोक्तं भाष्यकाराणां प्रयोगात्। किन्तु सूत्रं तु एवं वर्तते, अध्युत्तरपदादेव अयं खः इति। स्वाधीनोच्चारणक्षमं यथा भवति तथा पठति इति। अहं पूर्वम् उक्तवान् क्रियाविशेषणस्य विवरणम् ईदृशेन वाक्येन कर्तव्यं। कीदृशेन वाक्येन? यथा भवति तथा इति। वेदभाष्येपि इयं रीतिः बहुत्र दृश्यते। एवञ्च स्वाधीनोच्चारणक्षमं यथा भवति तथा पठन्ति इत्यर्थः। एतेन वृत्तान्तं शम् इत्येवमादीन् इति भाष्यपाठः प्रामाणिकः, वृत्तान्तशः शम् इत्येवमादीन् इति शसन्तपाठः प्रामादिकः इति ज्ञेयम्। वृत्तान्तं शम् इत्येवमादीन् इति भाष्यपाठः इति भाष्यपाठः प्रामाणिकः इति। वृत्तान्तशः इति पूर्वम् इदानीम् उपलभ्यमाने पुस्तकेपि वृत्तान्तशः शम् इत्येवमादीन् इति वर्तते। किन्तु अयं किं वदन्नस्ति? वृत्तान्तं शम् इत्येवमादीन् इति भाष्यपाठः प्रामाणिकः इति वदन्नस्ति। वृत्तान्तशः शम् इत्येवमादीन् इति शसन्तपाठः प्रामादिकः इति ज्ञेयम् इति। यद्यपि कैयटेन व्याख्यातं वृत्तान्तम् इति वीप्सायां शस् इति। अयम् अप्रामाणिकः पाठः इति वदन्नस्ति। कैयटेन यः पाठः समर्थितः सः प्रामादिकः इति। यतः वृत्तान्तम् इति क्रियाविशेषणम् इति उक्तवान्। भावप्रत्ययान्तत्वे विवक्षितार्थ अलाभादाः अद्यत्वे इति। भावप्रत्ययार्थः इति उच्यते चेत् नाम तस्य भावस्त्वतलौ इत्यनेन यः त्वप्रत्ययः किमर्थं न भवति इत्युक्ते प्रकृतिजन्यबोधे प्रकारीभूतो धर्मः भावः इति उच्यते। स च प्रकारः कदाचित् जातिर्वा गुणो वा क्रिया वा संज्ञा वा भवति। अजत्वम् इत्युक्ते जातिः, शुक्लत्वम् इत्युक्ते गुणः, पाचकत्वम् इत्युक्ते क्रिया, एवं देवदत्तत्वम् इत्युक्ते संज्ञा। किन्तु अद्य इत्यनेन एतद् कथञ्चिदपि न लभ्यते। अतः अद्यत्वशब्दः, अद्यत्वे इति शब्दः निपातः इति व्याख्यातम्। अभीष्टः अर्थः न लभ्यते। एवं विवाहादौ इत्यादिना तुरीयाश्रमग्रहः इति। विवाहादौ इति तुरीयाश्रमः गृहीतः इति।
तुरीयः नाम चतुर्थः। चतुर्थः इत्युक्ते ब्रह्मचर्यं, ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः एवं सन्यासाश्रमः। तत्र उच्यते तुरीयाश्रमे एवं त्वरिताः वर्तन्ते वेदम् अधीत्य। भाष्ये वक्ष्यमाणविवेकाय वृत्तसङ्कीर्तनम् उक्त इति। वक्ष्यमाणः अंशः वर्तते, अतः उक्तशब्दः स्वरूपमप्युक्तम् इति अग्रे उच्यते, तद्विषये उच्यते। उक्तः शब्दः स्वरूपमुक्तं प्रयोजनान्यपि उक्तानि इति। नाम उपसंहारः एवं क्रियते, यथा निगमनं तथा चेयं तस्मात् तथा इति, तथा उच्यते। भाष्ये उक्तशब्दः इति लौकिकानां वैदिकानां च इत्यनेन विषयभूतः शब्दः उक्तः। अत्र कीदृशः शब्दः अत्र अनुशिष्यते, शब्दानाम् अनुशासनम् इत्यत्र। एवमेव स्वरूपमपि उक्तम्। एवं गौर् इत्यत्र कः शब्दः इत्यनेन अथ गौर् इत्यादिना तदपि विचारितम्। अनन्तरं प्रयोजनान्यपि उक्तानि। अयम् उपसंहारः ग्रन्थस्य इति। यः आरब्धः विषयत्रयात्मकः सः इदानीं परिपूर्णः अस्ति इति। विषयप्रयोजननिरूपणम् एतावता कृतम् इति बोधयितुम्। अयम् उपसंहारः इत्युक्ते विषयप्रयोजनादिकं, यतः अनुबन्धचतुष्टयं वक्तव्यम् इति। तेनैव सम्बन्धाधिकारिणौ उक्तौ इति तौ पृथग्नोक्तौ। व्याकरणं यः अध्येतुमिच्छति सः एव अधिकारी। प्रतिपाद्यप्रतिपादकभावः सम्बन्धः इति कृत्वा तौ नोक्तौ इति। एवञ्च यदर्थमयम् आरम्भः कृतः सः पूर्णः इति अत्र तात्पर्यम्। शब्दः विषयः उक्तः येनोच्चारितेन इति तत् स्वरूपमुक्तं, प्रयोजनान्यपि उक्तानि। विषयप्रयोजनोक्तौ सम्बन्धाधिकरणावपि उक्तप्रायौ, अतः तौ पृथग् नोक्तौ इत्यपि उक्तवान् नागेशः। तर्हि एतावता शब्दानाम् अनुशासनं कर्तव्यम्। अथ शब्दानुशासनम् इत्युक्ते तत्र प्रासंगिकतया स्वरूपं, प्रयोजनम्, एवमेव तत्र विषयभूतः अंशः कः इति शब्दः इति एतदुक्तं। तर्हि शब्दानुशासनं कर्तव्यम् इति तावत्पर्यन्तम् आगतम्। अथ शब्दानुशासनम् इति यदुपक्रान्तं तद् पुनः उच्यते। शब्दानुशासनम् इदानीं कर्तव्यम्। किं शब्दोपदेशः कर्तव्यः? आहोस्वित् अपशब्दोपदेशः, आहोस्वित् उभयोपदेशः। तर्हि शब्दानाम् उपदेशः कर्तव्यश्चेत् त्रेधा अत्र एवं विकल्पः क्रियते, उभयोपदेशः। वस्तुतः शब्दोपदेशः कर्तव्यः इत्युक्ते साधुशब्दोपदेशः क्रियते चेत् अपशब्दोपदेशः न कर्तव्यः इति, अथवा अपशब्दोपदेशः कर्तव्यः इत्युक्ते परिशेषात् तद्भिन्नाः साधुशब्दाः इति ज्ञायते। तथापि हेयोपादे उपदेशे स्पष्टा प्रतिपत्तिर्भवति इति उभयोपदेशः उद्भावितः। हेयः शब्दः कः? ओहात्यागे परित्यक्तव्यः शब्दः कः? एवं उपादेयः शब्दः कः? स्वीकर्तव्यः शब्दः कः इति स्पष्टप्रतिपत्तिर्भवतु इत्येतदर्थम् एवम् उभयोपदेशः। यथा अन्तरङ्गपरिभाषायाः अनित्यत्वेनैव अन्तरङ्गानपविधीन् बहिरङ्गो लुग् बाधते, अन्तरङ्गानपविधीन् बहिरङ्गो ल्यब् बाधते इति एवं परिभाषाः सन्ति। यद्यपि तत्र अन्तरङ्गपरिभाषायाः अनित्यत्वम् उच्यते इत्येतावता एतेषु विषयेषु न प्रवर्तते इति बोधयितुं पुनः पृथगुक्तिर् अपेक्षते। नो चेत्
तर्हि कुत्र प्रवर्तते कुत्र न प्रवर्तते इति न ज्ञायते। अतः तत्र स्पष्टप्रतिपत्त्यर्थं ताः अपि परिभाषाः स्वीकृताः। तथा अत्रापि एते साधुशब्दाः इत्युक्ते एतद्भिन्नाः अपशब्दाः इत्युक्ते केचते इति विशिष्य स्पष्टप्रतिपत्त्यर्थं तथा उभयोपदेशः उद्भावितः। तदानीं लाघवम् आश्रित्य एवम् उच्यते, अन्यतरोपदेशेन कृतं स्यात्। साधुशब्दोपदेशेन वा केवल साधुशब्दोपदेशेन वा अथवा केवल अपशब्दोपदेशेन वा अन्यतरेणैव अन्यतरोपदेशेनैव इदं कृतं स्यात्, फलजनकं भवेत्। तद्यथा भक्ष्यनियमेन अभक्ष्यप्रतिषेधो गम्यते। भक्ष्यनियमः उच्यते चेत् अभक्ष्यः कः इति तत्र प्रतिषेधः अपि ज्ञायते, गम्यते नाम ज्ञायते, गत्यर्थत्वात् ज्ञानार्थकत्वम्। पञ्चनखाः भक्ष्याः इत्युक्ते गम्यते एतत् इतः अतः अन्ये अभक्ष्याः इति। पञ्चनखाः पञ्चैव भक्षणीयाः इति उच्यते चेत् पञ्चनखाः भक्ष्याः इति। तदानीम् अतः अन्ये अभक्ष्याः इति ज्ञायते। किमर्थं? पारिशेष्यात् ज्ञायते। अभक्ष्यप्रतिषेधेन च भक्ष्यनियमः। तद्यथा अभक्ष्यो ग्राम्यकुक्कुटः अभक्ष्यः ग्राम्यसूकरः इत्युक्ते गम्यते एतत् आरण्यः भक्ष्यः इति। अथवा निषेधेन अभक्ष्यः उच्यते किमिति? अभक्ष्यः ग्राम्यकुक्कुटः, ग्रामाद्यर्थयम् इति। ग्राम्यः ग्रामीणः, ग्रामे भवः ग्राम्यः अथवा ग्रामीणः इति वा। ग्राम्यश्चासौ कुक्कुटश्च ग्राम्यकुक्कुटः, सः अभक्ष्यः इत्युक्ते आरण्यः भक्ष्यः इति ज्ञायते। तद्वत् साधुशब्दः उच्यते चेत् अपशब्दः कः इति ज्ञायते। एवमिहापि यदि तावत् शब्दोपदेशः क्रियते गौरित्येतस्मिन् उपदिष्टे गम्यते एतत् गाव्यादयः अपशब्दाः इति। अथवा अपशब्दोपदेशः क्रियेत गाव्यादिषु उपदिष्टेषु गम्यते एतत् गौरित्येषः शब्दः इत्येषः शब्दः इति। गौः इति शब्दः नाम साधुशब्दः इति तात्पर्यम् इति। उभयोपदेशः किमर्थं त्यक्तः तत्र उच्यते कयटेन। यद्यपि प्रतिपत्तिः स्पष्टा, स्पष्टतरप्रतिपत्तिर्भवति इति कृत्वा उभयोपदेशः चोदितः इति उक्तम्, किन्तु गौरवं भवति, गौरवन्त भवति इति आह अन्यतरेति इति। शब्दापशब्दयोर्मध्ये अन्यतरोपदेशेनापि सिद्ध्यति इति। अन्यतर अन्यतम शब्दौ अव्युत्पन्नौ स्वभावात् द्विबहुविषये निर्धारणे वर्तेते। अन्यतर अन्यतम इति शब्दौ स्वभावादेव अन्यतर शब्दः द्विवचने, एवमेव अन्यतम शब्दः बहुवचने निर्धारणे वर्तते इति। नाम तयोर्मध्ये एकः इति। भेदद्वयावच्छिन्न प्रतियोगिताकः भेदः अन्यतरत्वम् इति उच्यते। भेदत्रयावच्छिन्न प्रतियोगिताकः भेदः, त्रयावच्छिन्नः इति उपलक्षणं चतुष्ट्वादीनामपि। एवञ्च भेदत्रयावच्छिन्न प्रतियोगिताकः भेदः अन्यतमत्वम् इति उच्यते। नाम द्वयोर्मध्ये एकः इत्यर्थः, अन्यतरः इत्युक्ते। एवम् अन्यतमः इत्युक्ते बहूनां मध्ये, भेदविशिष्टानां बहूनां मध्ये एकभेदविशिष्टः इत्यर्थः। पञ्चेति इति अर्थित्वात् भक्षणं प्राप्तं पञ्चसु पञ्चनखेषु नियम्यमानं सामर्थ्यात् अन्येभ्यः निवर्तते, न त्वयं विधिः अप्राप्तेरभावात्। अप्राप्तिरस्ति चेत् विधिरत्यन्तम् अप्राप्तौ इति उच्यते। अप्राप्तिरस्ति चेत् विधिः, किन्तु अर्थित्वात् भक्षणं तु प्राप्तं, रागतः भक्षणं प्राप्तं। यस्य बुभुक्षा वर्तते सः भक्षयति, भक्षणं करोति, खादति। भक्षधातुः
चौरादिकः अतः भक्षयति इत्युक्ते स्वयं भक्षणं करोति इत्यर्थेपि भक्षयति तस्मात् हेतुमण्णित्यपि भक्षयति इत्येव भवति। अर्थित्वात् भक्षणं प्राप्तम् अतः अप्राप्तिर्नास्ति प्राप्तिरस्ति प्राप्तिरस्ति चेत् तदानीं नियमः विधिरत्यन्तम् अप्राप्तौ प्रमाणान्तरेण केनचित् कश्चिदर्थः न प्राप्नोति चेत् तदानीं तत्र विधिः इति व्यवहारः। इदानीम् अत्र भक्षणं कथञ्चिदपि न प्राप्तम् इति न वस्तुतः शास्त्रेण न प्राप्तं किन्तु रागतस्तु प्राप्तम्। क्षुधं निवर्तयितुं भुञ्जीत इत्यर्थे कोऽपि विधिर्नास्ति अतः भक्षणं शास्त्रेण न विहितं किन्तु शास्त्रेण अविहितस्यापि शास्त्रेण नियमः क्रियते इति विशेषः अत्र। रागतः प्राप्तं यद् भक्षणं तस्यापि शास्त्रेण नियमः क्रियते। किञ्यत्तद्भ्यः अन्यत्र गतराभावादाः अन्यतरान्यतमेति किञ्यत्तद्भ्यः एव तत्र वर्तते कतरः कतमः इत्यादि यतरः यतमः एवं तत्र किञ्यत्तद्भ्यः इति अधिकारः अस्ति इति कृत्वा तेभ्यः अन्येभ्यः अयं प्रत्ययः न भवति खलु तर्हि कथम् अन्यतर अन्यतम इत्यत्र तरतम प्रत्ययौ इति चेत् तौ तरतम प्रत्ययौ न किन्तु अव्युत्पन्नौ तौ शब्दौ इति। तत्र सुशब्दोपदेशः प्रयोगविध्यर्थः अनुवादः इति। साधुशब्दोपदेशः सुशब्दोपदेशः नाम साधुशब्दोपदेशः प्रयोगविध्यर्थः अनुवादः इति उच्यते। नाम वस्तुतः विद्यमानाः एव ते प्रयोगाः शब्दाः सन्ति किन्तु सिद्धानामेव तेषां शब्दानां प्रयोगं कर्तुं सिद्धानामेव अयम् अनुवादमात्रम् इति। अपशब्दोपदेशस्तु प्रयोग प्रतिषेधार्थः। अपशब्दोपदेशः किमर्थः इत्युक्ते प्रतिषेधार्थः प्रयोग प्रतिषेधार्थः प्रयोगः न कर्तव्यः इति न ज्ञातव्याः इति न। किमर्थं साधुशब्दे उपदिष्टे अपशब्दः अपि ज्ञातः एव भवति अतः निषेधः ज्ञानं प्रति न किन्तु प्रयोगं प्रति। पञ्चनखाः इत्यस्य नियमत्वं दर्शयति अर्थित्वात् इति। प्राप्तिरस्ति इति कृत्वा नियमः इति उच्यते। प्राप्तिश्च रागतः रागतः इत्युक्ते बुभुक्षा भवति चेत् भोक्तव्यम् अतः रागतः भक्षणं प्राप्तम्। नियम्यमानम् इति बोध्यमानम् इत्यर्थः। पञ्चसु पञ्चनखेषु नियम्यमानं सामर्थ्यात् अन्येभ्यः निवर्तते इति। तद्भक्षणम् अर्थित्वात् यद् भक्षणं प्राप्तं तत् नियम्यमानं सत् सामर्थ्यात् अन्येभ्यः निवर्तते इत्युक्ते तद्भिन्नेभ्यः निवर्तते इत्युक्ते पञ्चेतर पञ्चनखादि भक्षणं न कर्तव्यम् इति। ननु अस्य परिसंख्यात्वात् कथं नियमत्वेन व्यवहारः। नियमः परिसंख्या इत्यनयोः कश्चित् भेदः अस्ति। तत्र च अन्यत्र च प्राप्तो परिसंख्येति गीयते इति मीमांसकैरुच्यते। नाम किन्तु तत्र अवश्यकर्तव्यता नास्ति। अवश्यकर्तव्यता नास्ति इत्यस्य तात्पर्यं किम्? पञ्चनखाः भक्ष्याः इत्युक्ते एते अवश्यं भक्षणीयाः एव इति न किन्तु यदि भक्षणं प्राप्तं तदानीम् एतेष्वेव इति। एतावता अवश्यकर्तव्यता नास्ति। नियमः इत्युक्ते नियमविधौ तत्र अवश्यकर्तव्यता भासते
यथा दध्ना जुहोति इत्यत्र दधिकरणकः यागः। अतः नियमः नाम होमस्तु वस्तुतः पूर्वेणैव प्राप्तः, सोमेन यजेत इत्यादि। प्राप्तस्यैव पुनः नियमः क्रियते। एवञ्च तत्र अवश्यकर्तव्यता प्रतीयते नियमे, किन्तु पञ्चनखभक्षणं, पञ्चनखाः ये पशवः तेषां भक्षणम् अवश्यं कर्तव्यम् इति तु नोच्यते, किन्तु रागतः यदि प्राप्तं तदानीं क्रियते चेत् क्रियतां, नो चेत् न। अतः अवश्यकर्तव्यता नास्ति। एवञ्च तथा तादृशसन्दर्भे ते परिसङ्ख्या इति व्यवहरन्ति। एवञ्च इदानीं नियमत्वेन कथं व्यवहारः इति चेत् पाक्षिक अप्राप्तिक अप्राप्तांश परिपूर्णफलः नियमः इति। पाक्षिक अप्राप्तिक अंश अप्राप्त परिपूर्णफलकः यः भवति सः नियमः इति उच्यते। नियमः पाक्षिके सति इति तेषां नियमः विधिरत्यन्तमप्राप्तौ नियमः पाक्षिके सति तत्र चान्यत्र च प्राप्तौ परिसङ्ख्येति गीयते इति तल्लक्षणम् उच्यते तैः। पाक्षिका या अप्राप्तिः, एवं तत्र यः अप्राप्तः अंशः तत्परिपूरकः यः भवति सः नियमः इति उच्यते। उदाहरणार्थम् अस्मद्रीत्या व्याकरणरीत्या समन्वयः कर्तव्यश्चेत् तदानीम् अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्यनेन प्रातिपदिकसंज्ञा उच्यते। कृत्यद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा उच्यते। तत्र समासग्रहणं नियमार्थम् इति उच्यते। समासग्रहणं नियमार्थम् इति चेत् तत्र नियमार्थम् इत्यनेन पाक्षिका अप्राप्तिः इति उच्यते। पाक्षिका अप्राप्तिः इति कथं तत्र संगच्छते इति चेत् नियमस्य आकारः यदा उक्तः तदानीं यत्र संघाते पूर्वोभागः पदं तस्य चेत् तर्हि समासस्यैव इति उच्यते चेत् तेन वाक्यस्य न इति उच्यते। समासः अर्थवान्, समासः धातुर्न, समासः प्रत्ययः न, समासः प्रत्ययान्तोऽपि न। एवञ्च कृत्वा तत्र अर्थवत्सूत्रेणेव प्रातिपदिकसंज्ञा समासस्यापि सिद्ध्यति इति समासग्रहणं नियमार्थम् इत्युक्तम्। किन्तु तत्रैव पाक्षिका अप्राप्तिः इति उच्यते। यतः समासस्य अर्थवत्वं सर्वैः न स्वीक्रियते। सर्वैः समासे शक्तिरस्ति इति न स्वीक्रियते। अनन्तरं येषां तज्ज्ञानं वर्तते, समर्थः पदविधिः समर्थानां प्रथमाद्वा इति, तेषामेव इदं तत् प्रापकं भवति, अर्थवत्वप्रापकं भवति। तद् अज्ञानिनां नाम तत्सूत्रज्ञानरहितानां तत्र प्राप्तिर्न भवति। अतः पाक्षिका अप्राप्तिरस्ति चेत् तत्र नियमत्वेन व्यवहारः। अन्यनिवृत्तिफला च परिसङ्ख्या इति चेत् अन्यनिवृत्तिफला परिसङ्ख्या भवति। नाम पञ्चेतर पञ्चनख निवृत्तिरेव परिसङ्ख्यायाः प्रयोजनम् इति चेत् न। नाम वस्तुतः अयं भेदः वर्तते नियमे एवं परिसङ्ख्यायां। तर्हि प्रकृते नियमः इति कथमुच्यते? मीमांसकैः अत्र परिसङ्ख्या इति व्यवह्रियते, पञ्चपञ्चनखा भक्ष्याः इति। एवं प्रकृते नियमपदं कथं प्रयुक्तम् इति चेत् इति पूर्वपक्षः तन्न इति उच्यते। नियमेपि अप्राप्तांशपूर्णरूप फलबोधनद्वारा अर्थान्यनिवृत्तेः इति आर्थ अन्यनिवृत्तिः इति। तत्र अर्थ इति एक एव अकारप्रश्लेषः वर्तते, किन्तु आर्थ इति वर्तते।
नियमेऽपि अप्राप्तांश परिपूर्णरूप फलबोधनेन नियमेऽपि अप्राप्तांशः पूर्यते। यत्र यत्र अस्माभिः नियमः इति उच्यते तत्रापि कश्चित् अंशः अप्राप्तः एव भवति। यतः नियमशास्त्राणां विधिमुखेन प्रवृत्तिः निषेधमुखेन प्रवृत्तिः इति यदा उच्यते तदानीं विधिसूत्रस्य संकोचः क्रियते। विधिसूत्रार्थः संकुचितः कर्तव्यः। तत् संकुचितमर्थम् आदाय अत्र अस्य सूत्रस्य अप्राप्तिरस्ति, नाम अप्राप्तः अंशः नियमसूत्रेऽपि अस्ति इति। उदाहरणार्थम् अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्यनेन प्रातिपदिकसंज्ञा उच्यते चेत् तेन सूत्रेण समासः अपि प्रातिपदिकसंज्ञां प्राप्नोति इत्युक्तम्। किन्तु इदानीं तथा नोच्यते। किमुच्यते इत्युक्ते एतदारम्भसामर्थ्यात् समासग्रहणं नियमार्थम् इति उच्यते इति सामर्थ्यात् अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रार्थस्य संकोचः क्रियते। किमिति इत्युक्ते समास व्यतिरिक्तविषयकतया एव इत्युक्ते अर्थवत् इत्युक्ते समासव्यतिरिक्तं यदर्थवत् इति वक्तव्यम्। अतः समासविषये इदानीं पुनः न प्राप्तम्। नाम नियमशास्त्रस्य विधिमुखेन प्रवृत्तिः इति पक्षः वर्तते, निषेधमुखेन प्रवृत्तिः इत्यपि पक्षः वर्तते। विधिमुखेन प्रवृत्तिः इति यदा वयं वदामः तदानीं विधिः इत्युक्ते अप्राप्तौ इति वक्तव्यम्। अतः अप्राप्तिर्यथा भवति तथा वक्तव्यम्। अप्राप्तिश्च कथं भवति? अर्थवत्सूत्रस्य समासव्यतिरिक्तविषयकतया संकोचः क्रियते चेत् तदानीमेव समासविषये अप्राप्तिर्वर्तते। अतः तस्य विधिमुखेनैव प्रवृत्तिः इत्युक्ते समासस्य प्रातिपदिकसंज्ञा कृत्यध्यतसमासाश्च इत्यनेनैव, नाम कृत्यध्यतग्रहणस्य प्रकृते सम्बन्धः नास्ति, समासाश्च समासस्यापि प्रातिपदिकसंज्ञा तेनैव उक्ता इति कृत्वा। तथा च अत्रापि अप्राप्तः अंशः वर्तते। नियमशास्त्रस्य विधिमुखेन प्रवृत्तिः इति पक्षे सामान्यतः विधिशास्त्रं यद्वर्तते तस्य अर्थे संकोचः क्रियते। अतः समासव्यतिरिक्तार्थवदेव तत्र ग्राह्यम् इति संकोचः क्रियते। विधिमुखेन प्रवृत्तिः इति पक्षेपि संकोचः कर्तव्यः। निषेधमुखेन प्रवृत्तिः इति पक्षे इतोपि बहवः दोषाः भवन्ति। तदानीं किं भवति? नियमशास्त्रस्य निषेधमुखेन प्रवृत्तिः इति यदि उच्यते तदानीं समास इति पदं श्रुतं, किन्तु भवता अर्थः कः उच्यते? समासस्य तु प्रातिपदिकसंज्ञा अर्थवत्सूत्रेणैव सिद्ध्यति। अतः समासस्य इत्युक्ते वाक्यस्य इत्यर्थः, तेन वाक्यस्य न इत्युक्तम्। अनन्तरं सर्वत्र भवति इति उच्यते। समासः प्रातिपदिकसंज्ञकः भवति, कृदन्तं प्रातिपदिकसंज्ञकं भवति, तद्धितान्तं प्रातिपदिकसंज्ञकं भवति, एवं भवति इत्यध्याहारः क्रियते। किन्तु तत्र वाक्यं समाससंज्ञकं न भवति इति वक्तव्यम्। तदा किं जातम् इत्युक्ते श्रूयमाणस्य समासस्य इति पदस्य अर्थं परित्यज्य वाक्यस्य इति अश्रुतस्य अर्थस्य कल्पनं कर्तव्यम्। अनन्तरं भवति इति अध्याहारः सामान्यतः सर्वत्र क्रियते, तत्र तु न भवति इति वक्तव्यम्। एवञ्च श्रुतस्य हानिः, अश्रुतस्य कल्पना, प्राप्तस्य बाधः, एवं दोषाः बहवः सन्ति। विधिमुखेन प्रवृत्तिः इत्यत्रापि दोषः अस्ति। कः दोषः इत्युक्ते पूर्वसूत्रं समासव्यतिरिक्तपरकम् इत्युक्ते अर्थवत्सूत्रं समासव्यतिरिक्तपरकम्, समासव्यतिरिक्तः अर्थवानेव तत्र अर्थवत्पदेन ग्राह्यः इत्यपि सूत्रार्थे संकोचः क्रियते इति कश्चित् दोषः अस्ति। किन्तु अधिकदोषनियमापेक्षया
विधिमुखेन प्रवृत्तिः इत्येव न्याय्या इति वदन्ति शास्त्रकाराः। तदानीं किम् उच्यते इत्युक्ते तत्रापि यदा पूर्वसूत्रस्य समासव्यतिरिक्तविषयकता यदा उक्ता तदानीं समासविषये प्राप्तिर्नास्ति इत्यस्ति। प्रातिपदिकसंज्ञायाः प्राप्तिर्नास्ति। एवञ्च अप्राप्तिः वर्तते इति कृत्वा अप्राप्तांशपूरकः परिसंख्या इत्युक्ते अत्रापि अप्राप्तांशपूरकः परिसंख्याविधिः इति अयमपि सङ्गच्छते इति तात्पर्यम्। तदेव वदन्नस्ति नियमेऽपि अप्राप्तांश परिपूर्णरूप फलबोधनद्वारा आर्थ अन्यनिवृत्तेः तदानीम् अर्थात् अन्यस्य निवृत्तिर्भवति इत्युक्ते समासस्य भवति इत्युक्ते अर्थात् वाक्यस्य न भवति इति अर्थात् कल्प्यते। अतः आर्थी अन्यस्य निवृत्तिः इत्युक्ते समासस्य प्रातिपदिकसंज्ञा भवति इति इदानीं विधीयते। नम नियमसूत्राणां विधिमुखेन प्रवृत्तिः इति पक्षे तदानीं समासस्य प्रातिपदिकसंज्ञा अनेन सिद्ध्यति समासग्रहणेन, समासव्यतिरिक्तस्य अर्थवत्सूत्रेण सिद्ध्यति, किन्तु अर्थवत्सूत्रेण वाक्यस्यापि प्रातिपदिकसंज्ञा प्राप्नोति, किन्तु समासस्यैव भवति इति यदा नियमः उच्यते तदानीं वाक्यस्य न भवति इति अर्थात् निवृत्तिरुच्यते। अतः तत्र नियमत्वेन व्यवहारः कर्तुं शक्यः। अतः नियमेऽपि अप्राप्तांश परिपूर्णरूप फलबोधनद्वारा आर्थनिवृत्तेः सत्त्वेन अभेदमाश्रित्य उक्तेः। अभेदमाश्रित्य नियमपरिसंख्ययोः अभेदम् आश्रित्य एवं वक्तुं शक्यते इति। किं वक्तुं शक्यते? अभक्ष्यो ग्राम्यकुक्कुटः, अभक्ष्यः ग्राम्यसूकरः इत्यादिषु पञ्चनखाभक्ष्याः इति यद्वर्तते तत्र एवं कर्तुं शक्यं। किमिति? नियमपदेन व्यवहर्तुं शक्यम् इति। ये तु पंचपदस्य तदतिरिक्ते लक्षणा भक्ष्यपदस्य च अभक्ष्ये सा इति वदन्ति तेषां पदद्वये लक्षणा गौरवम्। पंचपदस्य तदतिरिक्ते लक्षणा पूर्वमुक्तं। किमिति इत्युक्ते समासपदस्य तदतिरिक्ते लक्षणा, अतः समासपदस्य वाक्यम् इत्यर्थः। अनन्तरम् अध्याहारे भवति इति अध्याहारः कर्तव्यः सामान्यतः। इदानीं तदध्याहारः तस्य न भवति। तस्य न भवति इत्युक्ते कस्य न भवति? भवति इत्यस्य अध्याहारः न भवति, किन्तु न भवति इत्यध्याहारः कर्तव्यः। अतः नाम भवति इत्यस्य न भवति इत्यर्थः इति वा। तदानीं निषेधमुखेन प्रवृत्तिः इत्यागच्छति। पूर्वं मया निषेधशास्त्राणां विधिमुखेन प्रवृत्तिः इति पक्षे समन्वयः उक्तः। इदानीम् अयं वदन्नस्ति नागेशः नियमशास्त्राणां निषेधमुखेन प्रवृत्तिः इति पक्षे अर्थः कथं वक्तव्यः? पञ्चनखाः भक्ष्याः इत्युक्ते अयं नियमः इत्युक्ते पंचपदस्य पंचेतर अर्थः, पंचेतरे अर्थः। एवं भक्ष्यपदस्य अभक्ष्यः इत्यर्थः। तत्र यथा समासपदस्य वाक्यम् इत्यर्थः, नाम वाक्ये लक्षणा। तदानीं किं भवति? समासस्य नियमशास्त्राणां निषेधमुखेन प्रवृत्तिः इति पक्षे समासस्य प्रातिपदिकसंज्ञा तेनैव सिद्धा, अर्थवत्सूत्रेणैव सिद्धा। यतः समासः अर्थवान्, धातुर्न, प्रत्ययः न, प्रत्ययान्तन्न, अतः तस्य अर्थवत्सूत्रेणैव सिद्धा इति कृत्वा अत्र अतिरिच्यमानं समासपदं समासव्यतिरिक्तमर्थं लक्षयति। समासव्यतिरिक्तः अर्थः कः? वाक्यम्।
एवञ्च समासपदस्य वाक्ये लक्षणा यथा पंचपदस्य पंचेतरे लक्षणा समासपदस्य वाक्ये लक्षणा एवं अत्र तु अभक्ष्यः इति भक्षणक्रिया अपि श्रुता वर्तते सूत्रेषु सामान्यतः क्रियापदं न भवति तथापि अस्तिर्भवन्ति परः अप्रयुज्यमानोऽप्यस्ति इति कृत्वा भवति इत्यर्थे यद्यपि अस्ति इति सर्वत्र प्रयोक्तव्यम् इति प्राप्नोति किन्तु तत्र अस्ति इति असधातुः धातुसामान्यस्य उपलक्षणम् इति कृत्वा भवति इति उच्यते तथा च भवति इत्यध्याहारः क्रियते सामान्यतः सर्वत्र आदैच्य वृद्धिसंज्ञकः भवति इति उच्यते तथा प्रसक्तस्य भवति इत्यस्य इदानीं न भवति इत्यर्थे लक्षणा अभक्ष्यः इत्यस्य भक्ष्यः पञ्चनखाः भक्ष्याः इत्यत्र भक्ष्यः इत्यस्य अभक्ष्यः इत्यर्थः इति तैरुच्यते तद्वत् भवति इत्यस्य न भवति इत्यर्थे लक्षणा इति वक्तव्यम् तदानीम् अधिकाः दोषाः प्राप्नुवन्ति इति पूर्वमुक्तं निषेधमुखेन प्रवृत्तिः इति पक्षे ये तु पञ्चपदस्य पञ्चातिरिक्ते लक्षणा भक्ष्यपदस्य च अभक्ष्ये सा नाम लक्षणा इति वदन्ति तेषां पदद्वये लक्षणा गौरवम् तस्य तात्पर्यं निषेधमुखेन प्रवृत्तिः इति मास्तु तर्हि किं भवतु इत्युक्ते नियमशास्त्राणां विधिमुखेन प्रवृत्तिः इत्येव भवतु विधिमुखेन प्रवृत्तिः इति पक्षेपि संकोचः कर्तव्यः अर्थवत् इति पदस्य समास व्यतिरिक्ते एव अर्थे शक्तिः इति वक्तव्यम् संकोचः कृतः नाम लक्षणया अयमर्थः कथं लभ्यते समास व्यतिरिक्त अर्थवानेव अर्थवत्पदेन ग्राह्यः इत्युक्ते अर्थवत्पदस्यापि तथा तस्मिन् अर्थे लक्षणा इति वक्तव्यम् किन्तु एकस्मिन्नेव पदे सा लक्षणा अत्र तु पदद्वयेपि लक्षणा एवं श्रुतहानिः अश्रुतकल्पना प्राप्तबाधः एवं दोषाः बहवः प्राप्नुवन्ति अतः तेषां पदद्वये लक्षणा गौरवम् लक्षणायाः आश्रयणे गौरवम् अस्यैव नियमत्वेन भक्ष्यनियमेन अभक्ष्यप्रतिषेधो गम्यते इति भाष्यविरोधश्च इदानीम् अयमेव नियमः इति उच्यते वस्तुतः भाष्यकारैः नियमत्वेन व्यवहृतः भक्ष्यनियमेन अभक्ष्यप्रतिषेधो गम्यते इति भाष्ये विरोधः अपि गम्यते इति लक्षणया गम्यते इति नोक्तम् नियमपदस्य तद्बोधके लक्षणायां सैव दोषः नियमपदस्य बोधके लक्षणा इति बोध नाम नियमः इत्युक्ते तद्बोधकः इति उच्यते चेत् तर्हि सोऽप्यर्थः कथं लभ्यते स एव दोषः एवम् अक्षर अस्वारस्यञ्च नियमः इत्यनेन बोधकः इति उच्यते चेत् तस्मात् पदात् अयमर्थः कथं लभ्यते लक्षणादोषः नास्ति अयमेव अर्थः इति चेत् अक्षरस्वारस्यमपि नास्ति नियम्यमानं भक्षणं सामर्थ्यात् अन्येभ्यः निवर्तते इति कैयटासङ्गतिश्च नियम्यमानं भक्षणं सामर्थ्यात् अन्येभ्यः निवर्तते तद्भक्षणं निवर्तते अन्येभ्यः पञ्चेतर पञ्चनखेभ्यः भक्षणं व्यावर्त्यते इत्युक्तं निवर्तते इति इदानीं निवर्तते इति कथम् एवं लक्षणा पंचपदस्य पंचेतरे इति ये वदन्ति तेषां कैयटपङ्क्तेः अन्वयः न भवति तेषां मते दृष्टान्तदार्ष्टान्तिकयोः अत्यन्तवैषम्यापत्तिश्च दृष्टान्तदार्ष्टान्तिकयोः सामान्यतः वैषम्यं भवति ईषद्वैषम्यं तु भवत्येव सर्वत्रापि तथा न भवति चेत् समानमेव भवति अतः दृष्टान्तदार्ष्टान्तिकयोः ईषत्तु वैषम्यं सर्वैः एषितव्यम् यथा रेखागवयन्यायेन एवं शास्त्रस्य उपदेशः इति उच्यते रेखागवयन्यायेन शास्त्रस्य उपदेशः इत्युक्ते गवयमृगः कीदृशः इत्युक्ते
रेखाः विलिख्य ईदृशाकारः गवयमृगः इति उच्यते। रेखागवय न्यायेन शास्त्रोपदेशः इति उच्यते। नाम गवयमृगः ईदृशः इति यथा रेखाभिरुच्यते तद्वत् अत्रापि शास्त्रमपि तथैव बोधयति इति। इत्युक्ते कोऽर्थः, इमाः रेखाः भवन्ति न तु गवयमृगः, किन्तु असत्यभूताभिः रेखाभिः सत्यभूतः गवयमृगः ज्ञाप्यते। तद्वत् असत्यभूतैः ध्वनिभिः सत्यभूतः नित्यभूतः स्फोटशब्दः ज्ञाप्यते। अयं शब्दान्तरात् शब्दान्तरस्य प्रतिपत्तिं वेदयते। अयं नाम पाणिनिः शब्दान्तरात् अनित्यभूतात् रेखागवयस्थानीयात् शब्दान्तरात् शब्दान्तरस्य नित्यस्य निरवयवस्य स्फोटात्मकस्य शब्दान्तरस्य प्रतिपत्तिं ज्ञानं बोधयति वेदयते इति। किन्तु अत्र इदानीं दृष्टान्तदार्ष्टान्तिकयोः यदि स्वरूपं पश्यामश्चेत् रेखागवयः दृष्टान्तः। रेखागवये रेखागवयः अपि सावयवः। रेखागवयेन बोध्यमानः यः वास्तवगवयः सोऽपि सावयवः। किन्तु दार्ष्टान्तिके ध्वनिरूपाः शब्दाः सावयवाः। ध्वनिरूपशब्दः सावयवः, किन्तु तैः ध्वनिभिः अभिव्यज्यमानः यः स्फोटः वर्तते सः निरवयवः। तर्हि तत्र रेखागवये व्यञ्जकः अपि सावयवः व्यङ्ग्यः अपि सावयवश्चेत् तर्हि अत्रापि तेन दृष्टान्तेन व्यञ्जकाः ध्वनयः अपि सावयवाः व्यङ्ग्यः स्फोटः अपि सावयवः इति तथा वक्तुं न शक्यते। यतः दृष्टान्तदार्ष्टान्तिकयोः ईषद्वैषम्यं तु भवत्येव। अत एव अत्र अत्यन्तवैषम्यम् इति प्रयुक्तवान् नागेशः। दृष्टान्तदार्ष्टान्तिकयोः अत्यन्तवैषम्यं वैषम्यापत्तिश्च इति किमुच्यते? अभक्ष्यः ग्राम्यकुक्कुटः इति निषेधपरतया विद्यमानं वाक्यम्। एवं पञ्चपञ्चनखाः भक्ष्याः इति उच्यते। पञ्चपञ्चनखाः भक्ष्याः इति। तर्हि दृष्टान्तः सः। तेन दृष्टान्तेन अत्र एते साधुशब्दाः एते एव प्रयोक्तव्याः, एतद्भिन्नाः न प्रयोक्तव्याः इति एवमुच्यते चेदपि एतद्भिन्नाः न प्रयोक्तव्याः इति इदानीं भवता तु तथा नोच्यते। एते प्रयोक्तव्याः इति चेत् एतद्भिन्नाः न प्रयोक्तव्याः इति तथा नोच्यते। किमुच्यते? पञ्चपदस्यैव पञ्चेतरे लक्षणा इत्युक्तम्। एवमेव भक्ष्यपदस्य अभक्ष्ये लक्षणा इति उच्यते। तर्हि निषेधपरतया यद्वाक्यं वर्तते तदेव लक्ष्यते। तर्हि पञ्चपञ्चनखाः भक्ष्याः इत्युक्ते पञ्चेतरपञ्चनखाः अभक्ष्याः इत्यर्थश्चेत् तर्हि साधुशब्दानाम् उपदेशः कर्तव्यः इति चेत् अपशब्दानाम् उपदेशः न कर्तव्यः इत्यर्थः आगच्छति। अतः आर्थं फलं तत् अर्थतः सः अर्थः लभ्यते चेदपि सः वाच्यार्थः न भवति। अतः दृष्टान्तदार्ष्टान्तिकयोः अत्यन्तवैषम्यं भवति इति व्याख्यातम्। अन्यनिवृत्तिफला परिसंख्या इति अभियुक्तोक्तिविरोधश्च। एवं कथनेन अन्यनिवृत्तिफला इति उच्यते। फला इत्युक्ते सः वाच्यार्थः न। अन्यनिवृत्तिः फलति इत्युक्ते अर्थात् ज्ञायते। अत एव सः उक्तवान् आर्थी निवृत्तिः, अत एव नियमशास्त्राणां विधिमुखेन प्रवृत्तिः इति तेन पूर्वं यद् व्याख्यातं तत् सङ्गच्छते। अंशतः अप्राप्तिरप्यस्ति। अंशतः अप्राप्तिः कथम्? अर्थवत्सूत्रस्य समासव्यतिरिक्ते सङ्कोचः, तदानीम् अंशतः अप्राप्तिरस्ति।
एवं च तत्र एवं तस्य समासस्य प्रातिपदिकसंज्ञा समासग्रहणेनैव क्रियते। तर्हि समासव्यतिरिक्तस्य वाक्यस्य तु निवृत्तिः बोध्यते, सा निवृत्तिः आर्थी भवति। अतः आर्थी निवृत्तिर्वक्तव्या इति चेत् सः शब्दार्थे एव भवेत् इति नास्ति। अत एव अन्यनिवृत्तिफला परिसंख्या अत्र अन्यनिवृत्तिफला इत्यनेन सा निवृत्तिः आर्थी इति कथने तस्य तात्पर्यम्। सिद्धस्य पुनर्विधानात् प्रापकप्रमाणस्य तदितर अविषयकत्वरूप संकोच कल्पनम्। सिद्धस्य विधानात् सिद्धस्यैव पुनः विधानं क्रियते। समासस्य प्रातिपदिकसंज्ञा अर्थवत्सूत्रेणैव सिद्ध्यते, तथापि पुनः विधीयते। कथं विधीयते? पुनः विधीयते इत्युक्ते कथं विधीयते? अर्थवत्सूत्रस्य समासव्यतिरिक्तविषयकत्वम् उक्त्वा समासस्य पुनः प्रातिपदिकसंज्ञा विधीयते। अतः सिद्धस्यैव अर्थात् अर्थवत्सूत्रस्य सूत्रेणैव सिद्धस्यैव पुनः एवं विधीयते। एवञ्च सिद्धस्य पुनर्विधानात् प्रापकप्रमाणस्य तदितर अविषयकत्वरूप संकोच कल्पनं क्रियते। तदतिरिक्त इत्युक्ते समास व्यतिरिक्त अविषयकत्वम् उच्यते। इत्युक्ते समास व्यतिरिक्त वाक्य अविषयकत्वम् उच्यते। इत्युक्ते वाक्यस्य प्रातिपदिकसंज्ञा न भवति इति उच्यते। अनेन विधिमुखेन प्रवृत्तिः इति पक्षः एव व्याख्यातः। तेन अन्येषां भक्षणाभावः तद्भक्षणे प्रायश्चित्तं च सिद्ध्यति इति। एवं प्रकृतेपि पञ्चनखाः भक्ष्याः इत्यत्रापि किं कर्तव्यम् इत्युक्ते रागतः भक्षणं प्राप्तं, तच्च भक्षणम् एतत् पञ्चनखादि इतरविषयकम्। पञ्चनखादि भक्षणविषयेपि भक्षणं प्राप्तम्, एवञ्च पञ्चनखभक्षणं कर्तव्यम् इति इदानीं विधीयते। यथा समासस्य सिद्धस्यैव प्रातिपदिकसंज्ञा सिद्धा तत्र, अतः सिद्धस्यैव पुनः विधीयते। तद्वदत्रापि भक्षणं प्राप्तमेव पुनः विधीयते। तेन सिद्धस्यैव पुनर्विधानात् पुनः अन्यस्य निवृत्तिः बोध्यते। अतः पञ्चेतर पञ्चनखस्य भक्षणं न कर्तव्यम्, अन्यनिवृत्तिः फलति, फलितार्थकथनं तत् भवति। अतः तेन अन्येषां भक्षणाभावः, पञ्चेतर पञ्चनखानां भक्षण अभावः, तद्भक्षणे च प्रायश्चित्तं सिद्ध्यति। एव समभिव्याहारे सोऽपि स्फुटम् अस्यार्थस्यैव द्योतकः। तत्रापि एव समभिव्याहारः यत्र वर्तते तत्रापि एवमेव नियमः कर्तव्यः। सोऽपि स्फुटम् अस्यार्थस्यैव द्योतकः, स्फुटम् अस्यैव अर्थस्य द्योतकः इति। अन्ययोगव्यवच्छेदः एवकारार्थः इति तु सामान्यप्रमाणसङ्कोचफलितार्थमादाय ज्ञेयः। अयोगव्यवच्छेदः अन्ययोगव्यवच्छेदः इति उच्यते। अन्ययोगव्यवच्छेदः एवकारार्थः इति उच्यते। वस्तुतः अन्ययोगव्यवच्छेदः नार्थः, अयोगव्यवच्छेदः एव अर्थः इति। अन्ययोगव्यवच्छेदः इति तु फलितार्थकथनं। तत्र यथा अन्यनिवृत्तिः फलैभूता, एवं वाक्यस्य संज्ञानिवृत्तिः फलीभूता, तद्वत् अन्ययोगव्यवच्छेदः इत्यपि एवकारार्थः इति। सः प्रापक सामान्यप्रमाणसङ्कोचस्य फलितार्थकथनं तत्। अतः भक्ष्यनियमः इति इत्यस्य भक्ष्य अनुमितरूपः उपदेशः इत्यर्थः। भक्ष्यनियमः इत्युक्ते एते भक्ष्याः इति अवगम्यते इति। किं पुनरत्र ज्यायः इति तद्भाष्यम् एवम् उक्तस्य यद् उद्योतनं तच्च श्वः पठामः, श्वः पठिता स्मः। अस्तु। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत् तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि।
यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां तां शारदां प्रणमाम्यहम्। सा